11 नंबर सूत्र तृतीय पटलर 11 नंबर सूत्र बाहर कर पढ़ा जोठी कि स्वर मानकर संधि विषय रे धर उदात्त उदात्त संधि है कौन स्वर हम उदात्त उदात्त सांगे स्वरितर स्वर संधि है कौन हम उदात्त सांगे अनुदात्त हेले तो स्वरित ही हम किंतु उदात्त सांगे जदि स्वरित है ताहले कौन हम स्वरित सांगे अनुदात्त है ताहले कौन हम यही सब कथा अच्छी आम 11 नंबर सूत्र आग को आम से सब पढ़ा और से मोस्ट इम्पोर्टाट पे मन मन ध्यान देना देख। अच्छा 8 नंबर आम 11 नंबर सूत्र देख उदात्तादि स्वराणाम संधि उदात्त प्रभृति स्वर मानकर संधि देख उदात्त उदात्त बत्ये कि भाव उदात्तम संध्यक्षरम संध्यम अक्षरम लिखाई तो उदात्त एक संधि है जगार ये सूत्र रे संधि है देख उदात्त बत् एक भाव है उदात्त भली एटा एक भाव को प्राप्त होची माने उदात्त संज्ञा होची उदात्तम संध्यम अक्षरम माने उदात्त रे उदात्त मिसिले ता माने उदात्त रे उदात्त मिसिले जो संधि वर्णटा हम तार स्वर मध्य उदात्त ही हम बुझीपार पिला माने किसी कष्ट नहीं तुमको केवल शब्द मान सहित परिचित हबार अच्छी आउ ए किसी कष्ट सेमती गोटे किसी ना जमी तुम्हें दीर्घ संधि पढ़ुच से तो आम वर्ण मानकर संधि किंतु एठी गुरुत्वपूर्ण होची स्वर मान भितर संधि है तेणु उदात्तवत् एक भाव उदात्तम संध्यम अक्षरम देख उबटा उबट भाष्य कौन कहले इदानीम पदांत पदाद्यो संधि कहाँ कहाँ भितर हुए पदांत एवं पदादि भितर संधि होता है तो इदानीम पदांत पदाद्यो संधौ संधि होती जगह संधौ ये कौन होती पिला माने कौ सूत्र अनुसार संधि होती संधा बुदात्तानुदात्त स्वरित प्रचिता नाम एठी मते कह संधा बुदात्ता नाम जो होती कौ संधि होती कौ सूत्र अनुसार से संधि होती एचो यबायाबह वेरी गुड एठी कौन अच्छी माने संधौ युक्त उदात्त अनुदात्त स्वरित ओ अच्छी वेरी गुड तो ओ अच्छी आवादेश होती साधा उदात्तानुदात्त स्वरित प्रचितानां बलाबलम आहह बलाबलम माने किए बलशाली ए तीनटा जाक जो स्वर रही संधि कला बेले जी बलशाली प्रकृत में संधि वर्णटा से स्वर को प्राप्त हम तेणु एमानकर बलाबलत्व बल एवं अबलत्व माने किए शक्तिशाली कौ स्वर कौटा दुर्बल स्वर सेटार विचार तुम मैंने यही कथा पढ़ी सारापर तुम जापर जे ये जो चार्टा स्वर रहिला चार्टा स्वर उदात्त अनुदात्त स्वरित प्रचय ये चारिटा जाक स्वर मान भितर किए हूँ सबुठ बलशाली किए किए तुम्हें एक कथा सब जापर है इदानीं पदांत पदाद्यो संधौ उदात्त अनुदात्त स्वरित प्रचयानां बलाबलमाह आ भितर किए बलशाली किए कम बलशाली ता जना पड़ो जस्मिन एक भावे जस्मिन जो ठारे माने जो वर्ण रे एक भाव होची एक भाव होची माने दुईटा स्वर मिलन है कि गोटे स्वर हम पूर्वम उत्तरं वा उदात्तं भवति पूर्वम उत्तरं पूर्व रे उदात्त अच्छी उत्तर माने पर माने पदादि मध्य पदांत उदात्त अच्छी पदादि उदात्त अच्छी ताहले इतरस्तु चतुर्णां स्वराणां अन्यतमः सह उदात्तवान एक भाव तेणु जो चार्टा जाक स्वर रही ता भीतर अन्यतम उदात्त स्वर से जगार हम ताने पूर्व पदादि ए सरी पदांत पूर्व स्वर एवं पदादि ताने उत्तर स्वर जदि उदात्त रहिला दीटा जाक मिसिकी जो संधि वर्ण हम सेठा मध्य उदात्त ही हम ताने उदात्त उदात्त मिसिले उदात्त बुझीगला तो तस्मिन् उदात्तवत् एक भावे उदात्तवत् एक भाव उदात्तवत् हम उदात्तवत् माने उदात्त ही हम उदात्त भली हम कहिबार अर्थ उदात्त श्रुति हम उदात्त श्रुति नुहे उदात्तवत् उदात्त श्रुति कहीदेले प्रचय हो पिला मैंने तेणु एक भावे उदात्तम संध्यम अक्षरम जानियात तेणु संधि अक्षरटा को उदात्त स्वर बोली जानिबा उचित द्वयोः एबे उदाहरण देखिबा आम लेखिकी देखा उदाहरण देखापी लिखा दरकार मु लिखिदे तुम मैंने देख सेयार करुच्ची देख देख द्वयोः प्रथम द्वयोः उदात्तयोः दीटा उदात्त भितर जदि संधि है अच्छा है देख द्वयोः उदात्तयो क तुम ये भाव में लिख पिला माने मु तुमको लिखी तुम्हें लिख तो द्वयोः उदात्तयोः दीटा उदात्तर जदि संधि है उदाहरण होची तानी नरा जुजुषाणोपजातम
ମୁଁ ତୁମକୁ ମାନେ କଲର୍ ଚେଞ୍ଜ କରିକି ଲେଟର୍ ଦେଖେଇଛି କେଉଁଠି ସନ୍ଧି ଅକ୍ଷର କେଉଁଟା ସନ୍ଧି କେଉଁ ଜାଗାରେ ହେଇଛି। ତାନି ନରା ଜୁଷଣା ଜୁଷଣା ଉପୟାତମ ପ୍ରକୃତରେ ତୁମେ ଦେଖ ପଦପାଠରେ କ'ଣ ହେଇଛି ତାନି ନରା ଯୁଜୁଷାଣ ଉପୟାତମ। ଏଟା ଋଗ୍ବେଦ ଦ୍ୱିତୀୟ ମଣ୍ଡଳ 39 ନମ୍ବର ସୂକ୍ତର 8 ନମ୍ବର ମନ୍ତ୍ର। ତ ଦେଖ ସଂହିତା ପାଠର ସ୍ୱର ଦେଖ ତାନି ତ ଏଠି ଉଦାତ୍ତ ନି ଏଠି ସ୍ୱରିତ ନରା ଦୁଇଟା ଯାକ ହେଉଛି ତୁମର ଏଇଟା କ'ଣ ହେବ ପ୍ରଚୟ ହେବ ସ୍ୱରିତ ପରେ ଅଛି। ଯୁଜୁଷାଣ ଯୁଜୁଷାଣ ଅନୁଦାତ୍ତ ଅଛି ତେଣୁ ଏଇଟା ପ୍ରକୃତରେ ଏଇଟା ଅନୁଦାତ୍ତ କିନ୍ତୁ ଏଠି ପ୍ରଚୟ ହେଇଛି ଏଠି ଉଦାତ୍ତ ଶ୍ରୁତି ହେଇଛି। ଯୁଜୁଷାଣ ଉପୟାତମ ଯୁଜୁଷା ହେଉଛି ଅନୁଦାତ୍ତ ଣୋ ଣୋ ଏଠି ପିଲାମାନେ ଉଦାତ୍ତ କାହିଁକି ଆମେ ଜାଣିବା ପ ସ୍ୱରିତ ୟାତମ ୟାତମଟା ପ୍ରକୃତରେ ଏଠି ଅନୁଦାତ୍ତ କିନ୍ତୁ ସର୍ବ ଅନୁଦାତ୍ତ ପଦ ସେଟା କିନ୍ତୁ ଏଠି ସ୍ୱରିତ ପରେ ଅଛି ଯେଉଁଥିପାଇଁ ସେଟା କ'ଣ ହେଇଛି ଶ୍ରୁତି କ'ଣ ହେଇଛି ଉଦାତ୍ତ ଶ୍ରୁତି। ତ ତାନି ନରା ବୁଝି ହେଉଛି ଦେଖାଯାଉଛି ପିଲାମାନେ ଦେଖିପାରୁଛ ତ ହଁ ତାନି ନରା ତାନି ତାନିଟା ଯାହା ଅଛି ସେୟା ରହିଲା ନରା ନ ଅନୁଦାତ୍ତ ହଁ ରା ତୁମର ଅନୁଦାତ୍ତ ହେଲେ ରା ହେଉଛି ଉଦାତ୍ତ। ଯୁଜୁଷାଣରେ ତିନିଟା ଯାକ ପ୍ରଥମ ବର୍ଣ୍ଣ ହେଉଛନ୍ତି ଅନୁଦାତ୍ତ କିନ୍ତୁ ନା ହେଉଛି ତୁମର ଉଦାତ୍ତ ଏବଂ ଉପ ଉ ହେଉଛି ଉଦାତ୍ତ ପ ସ୍ୱରିତ ୟାତମ ସର୍ବାନୁଦାତ୍ତ ପଦ। ତେଣୁ ଆମର ସନ୍ଧି ହେଇଛି ଣୋ ଏଣ ଆକାର ଏବଂ ଉକାର ମିଶିଲେ ଓକାର ହେଇଛି ଏଇଠି ହେଇଛି ସନ୍ଧି। ତେଣୁ ଯୁଷେଣୋପ ଯେଉଁ ହେଇଛି ଣୋ ହେଲା ଏଠି ଉଦାତ୍ତ ଯୁକ୍ତ ଉଦାତ୍ତ ମିଶିଲେ ଉଦାତ୍ତ। ବୁଝିପାରିଲ ବୁଝିହେଲା ଏବେ ପିଲାମାନେ ତୁମେ ତାକୁ ରାଉଣ୍ଡ କଲର୍ ତ ତୁମେ କରିପାରିବନି ତୁମେ ତାକୁ ରାଉଣ୍ଡ ବୁଲେଇ ଦିଅ ହେଲା। ତୁମେ ଯେତେବେଳେ ତୁମର ଲେଖୁଛ ରାଉଣ୍ଡ କରିଦିଅ ରାଉଣ୍ଡ କରିଦେଲେ ତୁମେ ସେଇଟା ବୁଝିପାରିବ। ଏତିକିକୁ ରାଉଣ୍ଡ କରିଦେବ ଏଇଟା ରାଉଣ୍ଡ କରିଦେବ ହେଲେ ତୁମେ ବୁଝିପାରିବ ହେଲା। ତ ତାନି ନରା ଯୁଜୁଷାଣ ଣୋପଜାତମ ଏଠି ଣୋ ହେଉଛି ତୁମର ସନ୍ଧିସ୍ୱର ଉଦାତ୍ତ ମିଶିକି ଉଦାତ୍ତ ହେଇଛି ହେଲା। ତାପରେ ନେକ୍ସଟ ଉଦାହରଣକୁ ଆସ। ଏ ନେକ୍ସଟ ଉଦାହରଣରେ କ'ଣ ହେଇଛି ଜାଣିଛ ସ୍ୱରିତ ଦୁଇଥର ସନ୍ଧି ହେଇଛି ସେଠି ଦୁଇଥର ସନ୍ଧି ହେଇଛି ଦୁଇଟାର ଉଦାହରଣ ସେଇଟା କିନ୍ତୁ ସେଇଟା ଗୋଟେ ଉଦାହରଣ ହେଇଥିବାରୁ ମୁଁ ଗୋଟେରେ ରଖିଛି। ତ ପ୍ରଥମେ ସନ୍ଧି ହେବ ସ୍ୱରିତ ଏବଂ ଉଦାତ୍ତ ଭିତରେ ତାପରେ ପୁଣି ଉଦାତ୍ତ ଅନୁଦାତ୍ତ ଭିତରେ ସନ୍ଧି ହେଇଛି ବୁଝିହେଲା। ହଁ ଉଦାତ୍ତ ଅନୁଦାତ୍ତର ବି ସନ୍ଧି ହେଲା ଫଳରେ ଉଦାତ୍ତ ଏବଂ ହଁ ଉଦାତ୍ତ ଅନୁଦାତ୍ତର ସନ୍ଧି ହେଲେ ପ୍ରକୃତରେ କ'ଣ ହେବା କଥା ପିଲାମାନେ ସ୍ୱରିତ ହେବା କଥା କିନ୍ତୁ ଏଠି ସ୍ୱରିତ ନୁହେଁ ଏଠି ଯେଉଁ କଥା କୁହାଯାଇଛି ଏଠି ସ୍ୱରିତ ହେଇନି ଏଠି ବଳବତ୍ତର ଯିଏ ସ୍ୱର ସନ୍ଧି ଏଠି ଆମର ପଦରେ ସ୍ୱର ନିର୍ଣ୍ଣୟ ହେଉନି ଆମର ଏଠି ସନ୍ଧିରେ ସ୍ୱର ନିର୍ଣ୍ଣୟ କଥା ଏଠି କୁହାଯାଉଛି ହେଲା। ସେଇଥିପାଇଁକା ଏ କଥା ହେଇଛି ଇନ୍ଦ୍ରେହି ମତ୍ସ୍ୟନ୍ଧସଃ ଉଦାହରଣ ହେଉଛି ଇନ୍ଦ୍ରେହି ମତ୍ସ୍ୟନ୍ଧସଃ ଏଟା ରୁକ୍ ପ୍ରଥମ ମଣ୍ଡଳର 9 ନମ୍ବର ସୂକ୍ତର 1 ନମ୍ବର ମନ୍ତ୍ର ହେଲା। ଇନ୍ଦ୍ରେହି ଏଠି ସନ୍ଧି ଏଇ ଜାଗାରେ ହେଇଛି ଇନ୍ଦ୍ରେରେ ହେଇଛି ସନ୍ଧି ହେଲା। ତ ଇନ୍ଦ୍ରେହି ଯେଉଁ ସନ୍ଧି ହେଇଛି ସେଇଟା ଦୁଇଥର ସନ୍ଧି ହେଇଛି ବୋଲି କୁହାଯାଇଛି। ତଥ ତାର ସ୍ୱର ନିର୍ଣ୍ଣୟ କର ସ୍ୱର ଆମର ସଂହିତା ପାଠର ସ୍ୱର କ'ଣ ଇନ୍ଦ୍ରେହି ଦିହିଟା ଏଠି ଅନୁଦାତ୍ତ ସେମିତି ନ୍ଧ ହେଉଛି ତୁମର ସ୍ୱରିତ ତେଣୁ ସ୍ୱରିତ ପରେ ଯେଉଁଟା ଅଛି ସେଇଟା ପ୍ରଚୟ ସହଟା ପ୍ରଚୟ। ଆଚ୍ଛା ପଦପାଠ କରିବା ପଦପାଠ କଲେ ଇନ୍ଦ୍ର ହଁ ଏଠି ସନ୍ଧି ହେଇଛି ଇନ୍ଦ୍ର ଆ ଇହି ଏଇ ପ୍ରକାର ସନ୍ଧି ହେଇଛି ଇନ୍ଦ୍ରରେ ଆ ମିଶିବ ଇନ୍ଦ୍ରଟା ସ୍ୱରିତ ପିଲାମାନେ ପଦପାଠରେ ଏବଂ ଆଟା ହେଉଛି ଉଦାତ୍ତ ତେଣୁ ସ୍ୱରିତ ଉଦାତ୍ତ ଭିତରେ ସନ୍ଧି ଆଗେ ହେବ ସ୍ୱରିତ ଉଦାତ୍ତ ଭିତରେ ସନ୍ଧି ହେଲେ ଇନ୍ଦ୍ରା ହେଇଗଲା ଇନ୍ଦ୍ରା ହେବାରୁ ସ୍ୱରିତ ଏବଂ ଉଦାତ୍ତ ଭିତରେ ସନ୍ଧି ହେଲେ ବି ବଳବତ୍ତର ହେଉଛି ପିଲାମାନେ ଉଦାତ୍ତ ତେଣୁ ଇନ୍ଦ୍ରା ଯେତେବେଳେ ଆମେ ଲେଖିଲେ ସନ୍ଧି କରିକି ଇନ୍ଦ୍ର ଏବଂ ଆ ମିଶିଲା ଇନ୍ଦ୍ରା ହେଲା ତେଣୁ ଇନ୍ଦ୍ରାର ସ୍ୱରିତ ପଳେଇଗଲା ଉଦାତ୍ତ ହିଁ ରହିବ। ବୁଝିପାରୁଛ ତୁମକୁ ଯଦି ଏଇ ପ୍ରକାର ପ୍ରଶ୍ନ ପିଲାମାନେ ଆସିବ ତୁମକୁ ଲେଖି ରଖ ଅବଜେକ୍ଟିଭ ଟାଇପ୍ ପ୍ରଶ୍ନ ଉଦାତ୍ତୟୋଃ ସନ୍ଧୌ କଃ ସ୍ୱରଃ ଜାୟତେ ଉଦାତ୍ତ ତେଣୁ ଉଦାତ୍ତୋଦାତ୍ତୟୋଃ
उदात्तोदात्तयोः सन्धौ सन्धौ कः स्वरः जायते? उदात्तस्वरः जायते, बुझिगला? उदात्तस्वरः जायते। सेमिति नेक्स्ट प्रश्न है परिबो जे स्वरितोदात्तयोः सन्धौ स्वरितोदात्तयोः सन्धौ स्वरितोदात्तयोः सन्धौ कः स्वरः जायते? कौ स्वरः वा स्वरित उदात्त भितर संधि हेले एठी हेकि मु देखैली परा स्वरित एवं उदात्त ए दुईटा भितर संधि हेला एठी द्रा हेला कोन हेछि सेटा स्वर हाँ उदात्त लेख से स्वरित उदात्तयोः सन्धौ कः स्वरः जायते? उदात्त स्वरः जायते। एई प्रश्न अलगा प्रकार भी पढ़ी परिबो कोन हेकि पढ़ी परिबो कि टिके भाबी के कहिलो बलाबलत्व विचार बोली एठी कहा हैछि तेणु एठी क्वेश्चन टा अलगा प्रकार हेई परिबो कोन हेई परिबो की कोइ परिबो अरे कुह कि जने कुह निर्मल कुह बड़ा बड़ा संधु कह रह जाए है तो निर्निवेदिता ठीक से कहलनि ए दीटा कथा नहीं कि पर आमे कहबा स्वरित एवं उदात्त भितरे किए बलशाली ए प्रकार प्रश्न है परिबनी तो तार कोन हबो संस्कृत स्वरित एवं उदात्त भितरे किए बलशाली आर संस्कृत करके मते कुह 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 केही भी कुह स्वरित उदात्त उदात्त ए दीटा स्वर रे किए बलशाली एटा प्रश्न हो परिबो आको संस्कृत करके कुह मते कुह पिला माने एथर मु केवल संस्कृत ही कहबी मो ओडिया रे कहिबारु सिना तो स्वरित दातयोः हां कुह मध्ये स्वरित यो सुन उदात्तयोः कहिदेला माने दीटा जाक भितरे आउ मध्ये लगेबा दरकार नै हला नेक्स्ट तापर कोन कुह निर्मल को जहाँ कहूच कुह मु सजाड़ी कस्मिन् स्वर बलवत्तर कस्मिन् कहीं हम कस्मिन् माने केउठारे स्वरटा को प्रथम एकवचन कहूच सेमती किम्र प्रथम एकवचन पुंगलिंग रे कहून कुह आउ थरे कुह सजाड़ी मु कहि सारली स्वरितोदात्तयोः कः स्वरः बलवत्तरः तुम्हें एति संस्कृत कहीपर मैं एथर खाली संस्कृत ही इदानीं मया केवलं संस्कृतमेव उच्यते ते अनेन एव भवतां तत्र संस्कृते सिद्धता आगमिष्यति लिखतु स्वरितोदात्तयोः कः स्वरः बलवत्तरः कः बलवत्तरः उत्तरं किं भविष्यति स्वरितोदात्तयोः कः स्वरः बलवत्तरः उत्तरम उदात्तः विसर्ग उदात्तस्वरः उदात्तस्वरः बलवत्तरः अत्र पश्यतु इन्द्र इन्द्र इति इन्द्र इत्यस्य वर्णस्य स्वरः स्वरितः आ इति वर्णस्य स्वरः उदात्तः एतयोः वेलनेन इन्द्रा भवति इन्द्रा इति पदं स्वरित उदात्त स्वरयुक्तं भवति तदनन्तरम् इन्द्रा इहि इति इ इत्यस्य स्वरः इन्द्रा इति उदात्तः जातः त इ इति अनुदात्तः इदानीम् उदात्त अनुदात्तयोः सन्धिः भवति उदात्त अनुदात्तयोः सन्धौ द्रा इ इत्यस्य सन्धौ द्रे इति पदं जायते द्रे इति वर्णः जायते द्रे इत्यस्य स्वरः किं भवति द्रे इत्यस्य अत्र स्वरचिह्नं नास्ति अतः अत्र स्वरः कः उदात्तः उदात्तः अत्र स्वरः उदात्तः अतः अत्र परन्तु वयं सामान्यरूपेण जानीमः उदात्त अनुदात्तयोः संयोगेन स्वरितस्वरः जायते
परन्तु तत्र पदे यदा स्वरनिर्धारणं भवति अर्थात् सङ्गीतपाठात् पदपाठं यदा भवति तत्र ततः सः सामान्यनियमः प्रयुज्यते। परन्तु अत्र सन्धौ तु उदात्त अनुदात्तयोः सन्धौ उदात्त एव जायते। अतः अपरः अत्रापि प्रश्नः एकः वर्तते। कः वक्तुं शक्यते? अत्रापि एकः प्रश्नः भवितुम् अर्हति। कः सः प्रश्नः? यथा पूर्वे जातः अत्रापि जातः, अत्रापि एकः प्रश्नः भवितुम् अर्हति। कः सः प्रश्नः? उदात्तानुदात्तयोः कः बलवत्तरः? लिखतु। उदात्तानुदात्तयोः कः बलवत्तरः? कः बलवत्तरः उदात्तानुदात्तयोः? उदात्तानुदात्तयोः कः बलवत्तरः स्वरः? उदात्तस्वरः। लिखतु। उदात्तस्वरः। ततः तृतीयम् उदाहरणं प्रति आगच्छतु। तृतीय उदाहरणे प्रचित उदात्तयोः सन्धिः निर्णीतः अस्ति। प्रचित स्वरितात् अनन्तरं यः उदात्तस्वरः वर्तते सः उदात्तश्रुतिः अथवा प्रचितः इति वयं जानीमः। अत्र प्रचित उदात्तयोः सन्धौ यः वर्णः तस्य वर्णस्य स्वरनिर्णयः क्रियते। किं भवति? उदाहरणं पश्यतु। शतं यथेमं शरदो नयातीन्द्रः। शतं यथेमं यथा इमं शरदः नयाति इन्द्रः इति प्रचित उदात्तेन लुप्तः। अत्र आलङ्कारिकरीत्या बहु सुन्दरं वाक्यमत्र उक्तमस्ति। किं वाक्यमस्ति जानाति? अत्र उबटभाष्येन एव लिखितमस्ति। उबटभाष्ये द्वादशसूत्रस्य उबटभाष्ये लिखितमस्ति उदात्तः तावत् सर्वान् स्वरान् लुम्पति। पश्यतु कीदृशं शोभनं वाक्यं। उदात्तस्वरः तावत् सर्वान् स्वरान् लुम्पति। लुम्पति नाम लुण्ठति। उदात्तस्वरः बलवान् स्वरः, अतः सः एव स्वरः अन्यान् सर्वान् स्वरान् विलुप्तान् करोति। लुम्पति लुण्ठति इति क्रियापदस्य प्रयोगः दृश्यते। एवं स्वरितः अनुदात्तं लुम्पति। यत्र स्वरितः अनुदात्तः तिष्ठति तत्र द्वादशसूत्रे वर्तते। स्वरितः अनुदात्तः जोटी बुझिपारे मते कह किंतु मु संस्कृत कहि एथर तुमर होनी नहले यत्र स्वरितः अनुदात्तः इति स्वरद्वयोः इति स्वरयोः सन्धिः भवति। तत्र स्वरितः बलवत्तरः, अतः स्वरितः अनुदात्तं लुम्पति। अतः स्वरितः अनुदात्तं लुम्पति लुण्ठति वा। तत्र स्वरितस्वरः अनुदात्तस्वरं विलोपं करोति। अत्र प्रचित उदात्तयोः सन्धिनिर्णयः क्रियते। शतं यथेमं, शतं श इति अनुदात्तः, यथा थे इति अनुदात्तः, शरदः स इति अनुदात्तः, दो इति अनुदात्तः, नया या इति अनुदात्तः, द्र इति स्वरितः। पदपाठेन किं भवति? शतं यथा इमं शरदः नयाति इन्द्रः। शतं श अनुदात्तः यथा वर्तते तथा अत्रापि वर्तते। यथा था तत्र संहितापाठे अनुदात्तः भवति, परन्तु अत्र पदपाठे स्वरितसंज्ञकः। इमम् इति इ अत्र किं जातमस्ति? स्वरित अनुदात्तयोः सन्धौ अनुदात्त एव तिष्ठति। तत्र अपरं सूत्रं वर्तते। अत्रत्यस्य सूत्रस्य अत्र प्रयोगः नास्ति। अतः अत्र यः सन्धिः जातः तस्य विचारः न कृतः दृश्यते। इमम् इति अनुदात्तः। पुनः शरदः श इति अनुदात्तः, दः इति स्वरितः। अत्र परन्तु अनुदात्तः वर्तते। संहितापाठे परिवर्तनं जातम् अस्ति, तत्र लक्षीकरोतु। नयाति स्वरितः, स्वरितात् परं यः वर्णः वर्तते तस्य का संज्ञा भवति? स्वरितात् अनन्तरं प्रचयस्वरः। शोभनम्। अत्र प्रचयति इति प्रचयस्वरः। प्रचयात् अनन्तरम् अत्र इन्द्रः
इ इति अत्र उदात्तस्वरः न्द्र अनुदात्तस्वरः त अत्र प्रचयस्य ति इति तत्र तथा अत्र उदात्तस्य इ इति एतयोः सन्धिः जायते ति इ दीर्घ इ यत्र भवति तद्दीर्घ इ इत्यस्य कः स्वरः भविष्यति इत्यत्र अस्माकं निर्णयस्य विषयः तत्ति इत्यत्र ति अत्र उदात्तस्वरः भविष्यति तेणु उदात्तः प्रचयं लुम्पति तेणु एतेषु स्वरेषु चतुर्षु स्वरेषु कः स्वरः बलवत्तरः यदि प्रश्नः स्यात् तर्हि उत्तरं भविष्यति उदात्तः इति उदात्तः इति एतेषु स्वरेषु एतेषु चतुर्षु स्वरेषु कः स्वरः बलवत्तरः उदात्तस्वरः बलवत्तरः अतः अत्रापि एकः प्रश्नः भवितुमर्हति कोऽपि वदतु अत्रापि एकः प्रश्नः कोऽपि वदतु अत्र कः प्रश्नः भवति पूर्ववत् प्रचितोदात्तयोः कः बलवत्तरः शोभनं कः बलवत्तरः उत्तरं किं भविष्यति उदात्तः लिखतु लिखतु प्रचितोदात्तयोः कः बलवत्तरः उदात्तः प्रचितोदात्तयोः कः बलवत्तरः उदात्तः अस्तु तर्हि अस्य सूत्रस्य व्याख्यानं करोतु लिखतु अत्र एकः दीर्घः प्रश्नः भवितुम् अर्हति कः दीर्घः प्रश्नः उदात्तादीनां प्रश्नं लिखतु उदात्तादीनां स्वराणां सन्धिविचारं करोतु उदात्तादीनां स्वराणाम् अत्र 11 सूत्रतः 16 सूत्रपर्यन्तमेव अयमेकः दीर्घः प्रश्नः उदात्तादीनां स्वराणां सन्धिविचारं करोतु अत्र किं प्रथमः बिन्दुः पायिण्ट् 1 इति एतत् सूत्रम् 11तमं सूत्रम् 11तमं सूत्रं किं भवति 11तमं सूत्रं भवति उदात्तवत् एकीभाव उदात्तं सन्ध्यम् अक्षरम् लिखतु उदात्तवत् एकीभाव उदात्तं सन्ध्यम् अक्षरम् ଠିक अछि ଟିକେ ଆମର ଇଏ ପାଇଁ କ'ଣ କହିଲ ଏଇଟା କ'ଣ ହେଇଥିଲା କେବେ ହେଇଥିଲା ମୁଁ କରିନି ଏଥିରେ ନେଟ ହେଇଥିଲା ଆଚାର୍ଯ୍ୟ ଆଡ଼ମିସନରେ ମୁଁ କରିନି ଏଇଠି କରିଛି ଠିକ୍ ଅଛି ଆମର ରୁଟିନ୍ ପାଇଁ କିଛି ନୋଟିସ୍ ହେଇଥିଲା ରୁଟିନ୍ ଦେବା ପାଇଁ ହଉ ଠିକ୍ ଅଛି हाँ अत्र लिखतु पदान्तपदाद्योः सन्धौ उदात्तानुदात्तस्वरितप्रत्ययानां गोटे शब्द उदात्तानुदात्त एक एव शब्दः उदात्तानुदात्तस्वरितप्रत्ययानाम्
बलावलत्वविचारः अस्मिन् सूत्रे क्रियते। अस्मिन् सूत्रे क्रियते। अस्मिन् सूत्रे क्रियते। एकी भावे संधौ वा एकी भावे संधौ वा संधौ वा यदि पूर्ववर्णः अथवा पदादिः तथा परवर्णः भूल कहली पूर्ववर्णः अथवा पदान्तः पूर्ववर्णः अथवा पदान्तः क्षम्यतां तत्र संशोधनं करोतु पूर्ववर्णः अथवा पदान्तः तथा परवर्णः अथवा पदादिः उदात्तः स्यात् उदात्तौ स्यातां लेख उदात्तौ स्यातां यतोहि अत्र वर्णद्वयं वर्तते उदात्तौ स्यातां तर्हि उदात्तादिषु चतुर्षु स्वरेषु अन्यतमः सः उदात्तवान् भवति। सः उदात्तवान् भवति। उदात्तवान् भवति। इदं सूत्रं प्रायेण चतुर्षु स्वरेषु उदात्तस्वरस्य बलवत्तरत्वम् उदात्तस्वरस्य बलवत्तरत्वं दर्शयति। उदाहरणानि बलवत्तरत्वं दर्शयति उदाहरणानि क द्वयोः उदात्तयोः सन्धौ इति सन्धौ अत्र सन्धौ इति लिखतु मया न लिखितमस्ति सन्धौ कः तत्र ध्वनिम् उद्घाटितः केन ध्वनिः उद्घाटितः अस्ति पिहितं करोतु द्वयोः उदात्तयोः सन्धौ अत्र लिखतु यथा पुस्तके लिखितमस्ति यथा मया अत्र लिखितमस्ति तथैव भवन्तः अपि लिखन्तु। तत्र मैक् पिहितं करोतु। द्वितीयम् उदाहरणं ख इति स्वरित उदात्तानुदात्तयोः सन्धौ सन्धिः अपि कर्तुं शक्यते न तु सन्धौ इति सन्धिः इति कर्तुम् अपि शक्यते। सन्धिः एतत् मया भवद्भिः सह तत्र किं करिष्यते मया तत्र आवण्टनं करिष्यते शेर् करिष्यते अतः तत्रैव पश्यतु अग्रे गमिष्यामः अग्रे गच्छामः।
अनन्तरं लिखिष्यन्ति भवन्तः। पुस्तके अपि वर्तते, एतत् पत्रमपि मया प्रेषितं स्यात्। अत्र 12 सूत्रं पश्यतु। अनुदात्त उदये पुनः स्वरितं स्वरितोपधे इति पश्यतु। अनुदात्तोदये पुनः स्वरितं स्वरितोपधे, अनुदात्त उदये पुनः स्वरितं स्वरित उपधे। अत्र अस्य सूत्रस्य कः अर्थः? परन्तु यदि अनुदात्तः अनन्तरं स्यात्, अर्थात् यदि अनुदात्तः पदादिः स्यात्, तर्हि तत्र अस्वरितः एव पूर्ववर्णः स्यात्, अर्थात् स्वरितः पदान्तः भवेत् तथा अनुदात्तः पदादिः भवेत्। तर्हि तत्र किं भवति? सन्धिजम् अक्षरं स्वरितसंज्ञकं स्यात्। अतः स्वरितेन अनुदात्तः लुण्ठते, स्वलुण्ठते, लुप्यते वा इति तत्र भाष्ये लिखितमस्ति। पश्यतु वटभाष्यम्। उदात्तः तावत् सर्वान् स्वरान् लुम्पति। अत्र पूर्वसूत्रम् एतत् वाक्यं सङ्केतयति। पूर्वसूत्रं किम्? उदात्तवत् एकीभावः जायते, जो अजत् लिखितमस्ति। तत्र उदात्तस्वरेण अन्ये सर्वे स्वराः एव लुण्ठिताः भवन्ति, लुप्ताः भवन्ति, विलुप्ताः भवन्ति इति अर्थः। अथ स्वरित अनुदात्तं लुम्पति इति एतद् दर्शयति। स्वरितेन अनुदात्तः लुप्तः भवति। अतः अत्रापि एकः प्रश्नः भवितुमर्हति। स्वरितानुदात्तयोः कः बलवत्तरः? लिखतु। स्वरितानुदात्तयोः कः बलवत्तरः? स्वरितानुदात्तयोः कः बलवत्तरः? वदतु। स्वरितानुदात्तयोः कः बलवत्तरः? स्वरितस्वरः। शोभनं, लिखतु। स्वरितस्वरः बलवत्तरः। स्वरितस्वरः बलवत्तरः। अत्र उदाहरणं भवति। तत्र अनुदात्त उदये पुनः अयं विशेषः। अनुदात्त उदये नाम अनुदात्तः यत्र पदादिः भवति, उदयं नाम अनन्तरम्, उत्तरे इति। तत्र यत्र उत्तरे भवति नाम पदादिः भवति, पूर्ववर्णात् अनन्तरमेव भवति। अनुदात्त उदये पुनः अयं विशेषः। यदि अनन्तरम् अनुदात्तः स्यात् तर्हि अत्र एषः एव विशेषः घटितः भवति। स्वरित उपधा अनुदात्तः स्वरितम् आपद्यते। स्वरित उपधा स्वरित उपधा नाम पूर्वे वर्तते। अनुदात्तः स्वरित उपधाः अनुदात्तः। उपधशब्दस्य संज्ञा व्याकरणदृष्ट्या उपधस्य का संज्ञा भवति? अचो अनन्तरा हलो अन्त्यादि टी। उपधा संज्ञा का भवति?